निजसल्लापमाधुर्ये विनिरुच्यते यच्चञ्जीरवन्नितश्रीपदां च परालीवन्दगमन महारावण्यसेवि सम्पत्करी समारूढे सिन्दूरविरसेवितायै नमः अस्माकमक्षितायै नमः विद्यापराक्रमारोपे निरीक्षणमहावासनध्यक्षायै नमः कामेश्वरसिद्धायै नमः शमण्डासुरञ्जगायै नमः ब्रह्मोपेन्द्रमहेन्द्रादि देवसुन्दरवैवृन्दिविवेदिन्यै नमः मणिपूरान्तरुदितायै नमः विष्णुवृन्दिविवेदिन्यै नमः कुण्डलिन्यै नमः विसदन्तरणीयस्यै नमः भावनायै नमः भावनागम्यायै नमः भवारण्यकुटारिकायै नमः पत्रप्रयायै नमः शाम्भव्यै नमः शारदाराध्यायै नमः शर्वायै नमः शर्व नमः निर्लेपायै नमः निराकाराय नमः निर्गुणाय नमः क्रोधशमन्यै नमः निर्लोभाय नमः लोभनाशन्यै नमः निस्संशयाय नमः संशयज्ञै नमः भवायै नमः भवज्ञायै नमः निर्विकल्पाय निर्व्याधाय नमः निर्वेदाय नमः निर्नाशाय नमः निर्भयन्यै श्रीबलामुजे हेमावां गणेवाभ्यां लाभ्यमानां।